पूर्वतने पाठे सत्सप्तमी प्रयोगस्य अभ्यासं कुर्वन्तः आस्म वयम्। अन्यत्रापि तस्य प्रयोगः भवति। कथमिति इदानीं पश्यामः। आरम्भे कानिचित् उदाहरणानि पठामः। सूर्ये अस्तं गते सति वयं गृहं प्रत्यागताः। शिक्षके आगते सति छात्राः तूष्णीम् अभवन्। श्रीरामे वनं गते सति दशरथः प्राणान् अत्यजत्। कौसल्यायाम् आगतायां सत्यां सीता उत्थितवती। त्वयि आगते सति अहं गृहे न आसम्। घण्टायां वादितायां सत्यां सर्वे छात्राः गतवन्तः। समये प्राप्ते सति सर्वे छात्राः गतवन्तः। वसन्तकाले सम्प्राप्ते सति कोकिलः कूजति। पुत्रेषु परीक्षायाम् उत्तीर्णेषु सत्सु माता सन्तुष्टा। अस्मासु आगतेषु सत्सु किमर्थं भवन्तः तूष्णीं स्थितवन्तः? धनिकेन धने दीयमाने सति भिक्षुकाः आगताः। सर्वेषु शयानेषु सत्सु चोरः गृहं प्रविष्टवान्। भक्तैः ध्याने क्रियमाणे सति वार्तालापं मा कुरु। राहुणा चन्द्रे ग्रस्यमाने सति भोजनं न करणीयम्। तया गीते गीयमाने सति सर्वाः तृप्तिम् अनुभूतवत्यः। बालिकायाम् आगतवत्यां सत्यां जनाः करताडनं कृतवन्तः। वृक्षे पतितवति सति वाहनानि स्थगितानि। गुरौ आहूतवति सति शिष्याः आगतवन्तः। पितामह्यां धान्यं स्थापितवत्यां सत्यां पक्षिणः समागताः। सूचनां दत्तवति राज्ञी सैनिकाः धावितवन्तः। पूर्वतने पाठे वयं शत्रन्तानां शानजन्तानां वा सप्तमीविभक्तिप्रयोगं दृष्टवन्तः। तदा सत्सप्तमीप्रयोगं दृष्टवन्तः। अत्र तु भेदः अस्ति। पश्यन्तु। सूर्ये अस्तं गते सति वयं गृहं प्रत्यागताः। अत्र गते इति क्तप्रत्ययान्तं रूपमस्ति। तथैव धनिकेन धने दीयमाने सति भिक्षुकाः आगताः। अत्र दीयमाने इति शानच् अस्ति, किन्तु कर्मणि शानजन्तं रूपमस्ति। तथैव बालिकायाम् आगतवत्यां सत्यां जनाः करताडनं कृतवन्तः। अत्र आगतवत्याम् इत्यत्र क्तवतु प्रत्ययान्तं रूपमस्ति। तन्नाम क्तप्रत्ययान्तानां कर्मणि शानजन्तानां क्तवतु प्रत्ययान्तानां चापि सत्सप्तमी प्रयोगः भवति इति अत्र ज्ञातवन्तः। अत्रापि एकवचनस्य द्विवचनस्य बहुवचनस्य चापि प्रयोगः भवति। यथा बालके गते अथवा बालके गतवती सति इति एकवचने, बालकयोः गतयोः अथवा बालकयोः गतवतोः सतोः इति द्विवचने, बालकेषु गतेषु बालकेषु गतवत्सु सत्सु इति बहुवचने पुल्लिङ्गे प्रयोगः भवति। स्त्रीलिङ्गे तु बालिकायां गतायाम् अथवा बालिकायां गतवत्यां सत्याम् इति एकवचने, बालिकयोः गतयोः अथवा बालिकयोः गतवत्योः सत्योः इति द्विवचने, बालिकासु गतासु अथवा बालिकासु गतवतीषु सतीषु इति बहुवचने प्रयोगः भवति। सत्सप्तमी प्रयोगे क्रियाद्वयं भवति इति वयं ज्ञातवन्तः। तत्र एका ज्ञापकक्रिया भवति, अन्या ज्ञाप्यक्रिया भवति। याने गच्छति सति वृक्षः पतितः।
अस्मिन् वाक्ये ज्ञापकक्रिया शत्रन्तेन शब्देन प्रयुक्ता अस्ति, यथा याने गच्छति सति इति। सस्येषु वर्धमानेषु सत्सु कृषिकः सन्तुष्टः। अत्र ज्ञापकक्रिया वर्धमानेषु सत्सु शानजन्तेन अत्र निर्दिष्टा अस्ति। पितरि गते सति बालकः क्रीडाम् आरब्धवान्। अत्र ज्ञापकक्रिया क्तप्रत्ययान्तरूपेण उक्ता अस्ति, गते सति इति। मया पुस्तके पठ्यमाने सति सम्भाषणं मा कुरु। अत्र ज्ञापकक्रिया कर्मणि शानच् प्रत्ययान्तेन रूपेण उक्ता अस्ति, पठ्यमाने सति इति। पितरि दृष्टवति सति बालकः धावितवान्। अत्र ज्ञापकक्रिया दृष्टवति सति इति क्तवतु प्रत्ययान्तरूपेण उक्ता अस्ति। कार्ये कृते सति गृहं गम्यताम्। अत्र ज्ञापकक्रिया कृते सति इति क्तप्रत्ययान्तरूपेण किन्तु कर्मणि रूपेण निरूपिता अस्ति। इदानीम् एतद्विषये कांश्चित् अभ्यासान् कुर्मः। प्रथमः अभ्यासः अस्ति, एतेषु वाक्येषु सत्सप्तमी प्रयोगयुक्तानां शब्दानाम् अधः रेखाङ्कनं कुरुता। हनूमति आगते सीता सन्तोषम् अन्वभूत्। हनूमति आगते अनयोः शब्दयोः अधः रेखाङ्कनं करणीयं। तथैव रामलक्ष्मणयोः आगतवतोः राक्षसाः पलायितवन्तः। विमानेषु आगतेषु बान्धवाः धावितवन्तः। शिशुषु रुदितवत्सु मातरः खिन्नाः जाताः। सर्वैः भोजने क्रियमाणे ते ताम्बूलम् आनीतवन्तः। तेन लेखे लिख्यमाने अतिथयः समागताः। अग्रिमः अभ्यासः अस्ति, एतेषां सत्सप्तमी रूपं लिखत इति। आरम्भे प्रथमाविभक्तौ रूपं दर्शितं भवति। भवद्भिः सप्तमीविभक्तिरूपाणि लेखनीयानि, यथा बालिका गता, बालिकायां गतायां। पार्वती प्राप्ता, पार्वत्यां प्राप्तायां। वृक्षाः कम्पिताः, वृक्षेषु कम्पितेषु। महिलाः रुदितवत्यः, महिलासु रुदितवतीषु। पर्णानि पतितानि, पर्णेषु पतितेषु। पुष्पं विकसितं, पुष्पे विकसिते। मित्रं धावितवत्, मित्रे धावितवति। यानानि गतवन्ति, यानेषु गतवत्सु। प्रमीला पठितवती, प्रमीलायां पठितवत्यां। सुधीन्द्रः नीतवान्, सुधीन्द्रे नीतवति। शिक्षिकाः पाठितवत्यः, शिक्षिकासु पाठितवतीषु। उच्यमानः विषयः, उच्यमाने विषये। श्रूयमाणानि गीतानि, श्रूयमाणेषु गीतेषु। रक्ष्यमाणाः शिशवः, रक्ष्यमाणेषु शिशुषु। नीयमाना पुत्री, नीयमानायां पुत्र्यां। गृह्यमाणः दण्डः, गृह्यमाणे दण्डे। अग्रिमः अभ्यासः अस्ति, आवरणे दत्तानां शब्दानां सत्सप्तमीरूपं लिखत इति। यथा पिता गतः इति आवरणे अस्ति। पितरि गते शिशुः रुदितवान्।
मधुरं क्रियमाणम् इति आवरणे अस्ति। मधुरे क्रियमाणे अग्रजः आह्वयति। नागराजः हसितवान्। नागराजे हसितवती नागवेणी दृष्टवती। कपाटिका उद्घाटिता। कपाटिकायाम् उद्घाटितायां वस्त्राणि पतितानि। विवाहः सम्पन्नः। विवाहे सम्पन्ने बान्धवाः निर्गताः। परीक्षाः समाप्ताः। परीक्षासु समाप्तासु बालाः प्रवासार्थं गतवन्तः। जलं नीयमानं। जले नीयमाने घटः पतितः। भवनानि निर्मीयमाणानि। भवनेषु निर्मीयमाणेषु विद्युत्सम्पर्कः प्राप्तः। अग्रिमः अभ्यासः अस्ति उदाहरणानुगुणं वाक्यानि परिवर्तयत। यथा यदा वाहनम् आगतं तदा आरक्षकः स्थगितवान्। वाहने आगते आरक्षकः स्थगितवान्। यदा वृष्टिः आगता तदा वस्त्राणि आर्द्राणि। वृष्ट्याम् आगतायां वस्त्राणि आर्द्राणि। यदा उपाहारः क्रियमाणः आसीत् तदा सेविका पतितवती। उपहारे क्रियमाणे सेविका पतितवती। यदा देशः सुभिक्षः जातः तदा जनाः सन्तुष्टाः। देशे सुभिक्षे जाते जनाः सन्तुष्टाः। यदा विज्ञापिका प्राप्ता तदा सः धनं दत्तवान्। विज्ञापिकायां प्राप्तायां सः धनं दत्तवान्। यदा गुरुः दृष्टः तदा सः नमस्कृतवान्। गुरौ दृष्टे सः नमस्कृतवान्। यदा शिशुना स्वप्नः दृश्यमानः आसीत् तदा उच्चैः क्रन्दनं श्रुतम्। शिशुना स्वप्ने दृश्यमाने उच्चैः क्रन्दनं श्रुतम्।